दयाशतकं श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमान् वेङ्कटनाथाय कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा ह्यदि। श्रीः प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इच्छुसारस्रवन्त्येव यन्मूर्त्या शर्करायितं विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिं श्रीनिवाससदयां बोधि परिवाह परम्परां कृतिनः कमलावासकारुण्यैकान्तिनो भजे दत्ते यत्सुक्तिरूपेण त्रिवेदी सर्वयोग्यतां पराशरमुखान् वन्दे भगीरथनये स्थितान् कमलाकान्तकारुण्यगङ्गाप्लावितमद्विधान् अशेषविघ्नशमनमनिकेश्वरमाश्रये श्रीमतः करुणाम्बोधो शिक्षास्त्रोत इवोत्थितं समस्तजननीं वन्दे चैतन्यस्तदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीं वन्दे वृषगिरीशस्य महिषीं विश्वधारिणीं तत्कृपाप्रतिघातानां क्षमया वारणं यया निशामयतु मां नीला यद्भोगपटलैर्ध्रुवं भावितं श्रीनिवासस्य भक्तदोषेष्वदर्शनं कमप्यनवदं वदिं वन्दे करुणावरुणालयं वृषशैलतटस्थानं स्वयं व्यक्तिमुपागतम् अकिञ्चननिधिं सूतिमपवर्गत्रिवर्गयोः अञ्जनाद्रीश्वरदयामभीष्टोमि निरञ्जनाम् अनुचरशक्त्यादिगुणामग्रेसरबोधविरचितालोकां स्वाधीनवृषगिरीशं स्वयं प्रभूतां प्रमाणयामि दयाम् अपि निखिललोकसुचिरतमुष्टिदय दुरितमूर्छनाजुष्टं सञ्जीवयतु दये मामञ्जनगरी नाथरञ्जनी भवति भगवति दये भवत्या वृषगिरिनाथे समाप्लुते तुङ्गे अप्रतिगमञ्जनानां हस्तालम्बो मदागसां मृग्यः कृपणजनकल्पलतिकां कृपापराधस्य निष्क्रिया माद्यां वृषगिरिनाथदये त्वं विदन्ति संसारतारिणीं विबुधाः वृषगिरिगृहमेधिगुणाबोधबलेश्वर्यवीर्यशक्तिमुखाः दोषा भवेयुरेते यदि नामदये त्वया विना भूताः आसृष्टिसन्ततानां पराधानां निरोधिनीं जगतः पद्मा सहाय करुणे प्रतिसञ्जरकेलिमाचरसि अचिदविशिष्टान् प्रलये जन्तूनवलौक्य जातनिवेर्धा करणकलेवरयोगं वितरसि वृषशैलनाथ करुणे त्वम् अनुगुणदशार्पितेन श्रीधरकरुणे समाहितस्नेह शमयसि तमः प्रजानां शास्त्रमयेन स्थिरप्रदीपेन रूढा वृषाचलपतेः पादे मुखकान्तिपत्रलच्छाया करुणे सुखयसि विनतान् कटाक्षविटपैः करापचेयफलैः नयने वृषाचलेन्दोस्तारा मैत्रीं ददानया करुणे दृष्टस्त्वयैव जनिमान पवर्गमकृष्टपक्षमनुभवति समयोपनतैस्तैव प्रहाहैरनुकम्पे कृतसम्प्लवा दरिद्री शरणागतसस्यमालिनीयं शैलेशकृषिबलं दिनोति कलशोदधि सम्पदो भवत्याः करुणे सम्पतिमन्त संस्कृतायाः अमृतां शमवैमि दिव्यदेहं मृतसञ्जीवनमञ्जनाचलेन्द्रो जलधेरिव शीतता दये त्वं वृषशैलाधिपते स्वभावभूता प्रलयारभटीनटीं तदीक्षां प्रसभं ग्राह्यसि प्रसत्तिलास्यं प्रणतप्रतिकूलमूलदाति प्रतिगः कोऽपि वृषाचलेश्वरस्य कलमे यव सापचायनीत्या करुणे किङ्करतां तवोपयाति अबहिष्कृतनिग्रहान् विदन्तः कमलाकान्तगुणास्वतन्त्रतादीन् अविकल्पमनुग्रहं दुहानां भवतीमेव दये भजन्ति सन्तः
कमलानिलयस्त्वया दयालुः करुणे निष्करुणा निरूपणे त्वम् अत एव हि तावकाश्रितानां दुरितानां भवति त्वदेव भीतिः अतिलङ्घितशासनेष्वभीक्ष्णं वृषशैलाधिपतिर्विजृम्भितोष्मा पुनरेव दये क्षमादिदानैर्भवति माद्रियते भवत्यदीनैः करुणे दुरितेषु मामकेषु प्रतिकारान्तरदुर्जयेषु खिन्नः कवचाय तया त्वयैव शार्गी विजयस्थानमुपाश्रितो वृषाद्रिं मयि तिष्ठति दुष्कृतां प्रदाने मितदोषा नितरान्विचिन्वति त्वाम् अपराधगणैरपूर्णकृच्छिः कमलाकान्तदये कथं भवित्री अहमस्म्यपराधचक्रवर्ती करुणे त्वं च गुणेषु सार्वभौमी विधिषु स्थितिमीदृशीं स्वयं मां वृषशैलेश्वर पादसात्कुरु त्वाम् अशिथिलकरणे स्मिन्नक्षत श्वासवृत्तौ वपुषि गमनयोग्ये वासमासादयेयं वृषगिरिकटकेषु व्यञ्जयत्सु प्रतीतैर्मधुमथनदये त्वां वारिधाराविशेषैः अविदितनिजयोगक्षेममात्मानभिज्ञं गुणलवरहितं मां गोप्तुकामादये त्वं परवति चतुरैस्ते विभ्रमैः श्रीनिवासे बहुमतिमनपायां विन्दसि श्रीधरन्योः फलवितरणदक्षं पक्षपातानभिज्ञं प्रगुणमनुविधेयं प्राप्य पद्मासहायं महति गुणसमाजे मानपूर्वं दये त्वं प्रतिवदिसि यथार्थं पाम्पनां मामकानाम् अनुभवति मघौघं नालमागामि कालः प्रशमयितुमशेषं निष्क्रियाभिर्न शक्यं स्वयमिति हि दये त्वं स्वीकृत श्रीनिवास शिथिलित भवभीतिः श्रेयसे जायसे नः अवतरणविशेषैरात्मलीलापदेशैरवमतिमनुकम्पे मन्दचिन्तेषु विन्दन् वृषभशिखरिनाथ स्वन्निदेशेन नूनं भजति शरणभाजां भाविनो जन्मभेदान् परहितमनुकम्पे भावयन्त्यां भवत्यां स्थिरमनुपदिर्हार्द्रं श्रीनिवासो ददानः ललितरुचिषु लक्ष्मीभूमिनीलासु नूनं प्रत्यति बहुमानं त्वत्प्रतिच्छन्दबुद्ध्या वृषगिरिसविदेषु व्याजतो वासभाजां दुरितकलुषितानां दूयमानो दये त्वं करणविलयकाले कान्तिशीकस्मृतीनां स्मरयसि बहुलीलं माधवं सावधाना दिशि दिशि गति विद्भिर्देशि कैर्नीयमाना स्थिरतरमनुकम्पे स्त्यानलग्रा गुणैस्त्वं परिगतवृषशैलं पारमारोपयन्ति भवजलधिगतानां पोतपात्री भवित्री परिमितफलसङ्गात् प्राणिनः किं पचाना निगमविपणिमध्ये नित्यमुक्तानुशक्तं प्रसदनमनुकम्पे प्राप्तवत्या भवत्या वृषगर्हरिनीलं व्याञ्छितं निर्विशन्ति त्वयि बहुमतिहीनः श्रीनिवासानुकम्पे जगति गतिमहिन्यां देवि सम्मन्यते यः सकलो विबुधसिन्धौ सन्निकर्षे वहन्त्यां शमयति मृगतृष्णावीचिकाभिः पिपासाम् आज्ञां ख्यातिं धनमनुचरा नादिराज्यादिकं वा काले दृष्ट्वा कमलवसतेरप्य किञ्चित् कराणि पद्माकान्तं प्रणिहितवतीं पालनेनन्यसाध्ये साराभिज्ञा जगति कृतिन संश्रयन्ते दये त्वां प्राजाप्रत्यप्रभृतिविभवं प्रेक्ष्य पर्यायदुःखं जन्माकाङ्क्षुवृषगिरिवने जग्मुषां तस्तुषां वा आशासानः कतिचन विभोस्त्वत् परिष्वङ्गधन्यैरङ्गीकारं क्षणमपि दये हार्दुतङ्गैरपाङ्गैः नाभिपद्मस्फुरणसुभगा नव्यनीलोत्पलाभा क्रीडाशैलं कमपि करुणे वृण्वति वेङ्कटाख्यं सीता नित्यं प्रसदनवती श्रद्धदानावगाह्य दिव्या काञ्चिज्जयति महती दीर्घिका तावकीना यस्मिन् दृष्टे तदितरसुखे गम्यते गोष्पदत्वं सत्यं ज्ञानं त्रिभिरवधिर्भिर्मुक्तमानन्दसिन्धुं त्वत्स्वीकारात्तमिह कृतिन सूरिवृन्दानुभाव्यं नित्यापूर्वं निधिमिव दये निर्विशन्त्यञ्जनाद्रौ
सारं लब्ध्वा कमपि महतः श्रीनिवासाम्बुराशेः काले काले गणरसवती कालिकेवानुकम्पे व्यक्तोन्मेषा मृगपतिगिरौ विश्वमाप्याययन्ति शीलो पद्मं चरति भवति शीतलं सद्गुणौघं भीमे नित्यं भवजलनिधौ मञ्जतां मानवाना मालां वार्तं वृषगिरिपति स्वन्निदेशाप्रयुक्ते प्रज्ञासारं प्रकृतिमहता मूलभागेन जुष्टं शाखाभेदैः सुभगमनघं शाश्वतं शास्त्रपाणिं विद्वत्सेवा कथकनिकशैर्वति पङ्काशयानां पद्माकान्तः प्रणयतिदये दर्पणं ते स्वशास्त्रं लीलादक्षां त्वदनवसरे लालयन्वि प्रलिप्सां मायाशास्त्राण्यपि शमयितुं त्वत्प्रपन्नप्रतीपान् दैवात् प्राप्ते वृषगिरितटं देहिनी त्वन्निधानात् स्वामिन् पाहीत्यवशवचने विन्दति स्वापमन्त्यं देवः श्रीमान् दिशति करुणे दृष्टिमिच्छस्त्वदीत्या मुद्वा तेन श्रुतिपरिषदामुत्तरेणाभिमुख्यं श्रेयः सूतिं सकृदपि दये सम्मतां यस्सखीं ते शीतोदारामलभतः जन श्रीनिवासस्य दृष्टिं देवादीनामयमनृतां देहवत्वेऽपि विन्दन् बन्धान् मुक्तो बलिभिरनगैः पूर्यते तत्प्रयुक्तैः दिव्यापाङ्गं दिशसि करुणे येषु सुदेशिकात्मा क्षिप्रं प्राप्ता वृषगिरिपतिं क्षत्र बन्ध्वादयस्ते विश्वाचार्ये विधिशिवमुखास्वादिकारोपरुद्धा मन्ये माता जडयव सुते वत्सला मादृशे त्वम् अतिकृपणोऽपि जन्तुरधिगम्य दये भवति मशीतिलधर्मसेतुपदवीं रुचिरामचिरात् अमितमहोर्मिजालमतिमङ्गभवाम्बुनिधिं भवति वृषाचलेश पदपत्तननित्यधनी अभिमुखभावसम्पदविसम्भविनां भविनां क्वचिदुपलचित्ता क्वचिदभृङ्गुरगूढगतिः विमलरसावहा वृषगिरीशदये भवति सपदि सरस्वतीय शमयत्यगमप्रतिगम् अपि करुणे जनस्य तरुणेन्दुविभूषणतामपि कमलासनत्वमपि धाम वृषाद्रिपतेः तरतमतावशेन तनुते ननुते विततिः परहितवर्ष्मणा परिपचेलिमकेलिमति द्रुतभुवनादये त्रिविधगत्यनुकूलतरा वृषगिरिनाथपादपरिरम्भवती भवति अविदितवैभवापि सुरसिन्धुरि वातनुते सकृदवगाहमानमपतापमपापमापि निगमसमाश्रिता निखिललोकसमृद्धिकरी भजदगकूलमुद्रजगति परितप्तिः प्रकटितहंसमत्स्यकमटाद्यवतारशता विबुधसरिचिर्यं वृषगिरीशदये वहसि जगति मितं पचा त्वदितरा तु दये तरला फलनियमोजिता भवति सन्तपनाय पुनः त्वमिह निरङ्कुश प्रशकणादिविभूतिमती वितरसि देहिनां निरवधिं वृषशैलनिधिं सकरुणलौकिक प्रभुपरिग्रहनिग्रहयो निर्यति मुपादिचक्रपरिवृत्ति परम्परया ममहीधरे शकरुणे वितरङ्गयतां श्रुतिमितसम्पदि त्वयि कथं भविता विषयः वृषगिरिकृष्णमेघजनितां जनितापहरां त्वदभिमतं सुवृत्तिमुपजीव्य निवृत्ततृषः बहुषु जलाशयेषु बहुमानमपोह्यदये न जहति सत्पथं जगति चातकवत् कृतिनः त्वदुदयतूलिकाभिरमुना वृषशैलजुषा स्थिरचरशिल्पिनैव परिकल्पितचित्रधियः यतिपतियामुनप्रभृतयः प्रतयन्ति दये जगति हितं नस्त्वयि भरन्त्यसनादधिकं मृदहृदये दये मृदितकामहिते महिते द्रुतविबुधे बुधेषु विततात्मधुरे मधुरे वृषगिरिसार्वभौमदयिते महिते महतीं भुवकनिते निदेह भवमूलहरां लहरीं
अकूपारैरेखादकसमयवैतण्डिकजवैरनिर्वाप्यां क्षिप्रं चपयुतुम विद्याख्य बडवां कृपे त्वं तत्रादृक्प्रतिम वृषपृथ्वीधरपति स्वरूपद्वैगुण्य द्विगुणा निजबिन्दुप्रवहसि विवित्सा वेताले विगम परिशुद्धेऽपि हृदये पटुप्रत्याहार प्रभृतिपुट पाकप्रचकिताः नमन्तस्त्वां नारायण शिखरि कूटस्थकरुणे निरुद्धोहा नृपति सुतनीतिं न जगति अनन्यादीन संभवति परतन्त्र प्रणमतां कृपे सर्वदृष्टा न गणयति तेषामपकृतिं पतिस्वत्प्रारार्थं प्रतयति वृषच्मादरपति व्यवस्थां वैयात्यादिति विकटयन्ति विहरसि अपां प्रत्युशस्त्रून् सहनमुने धर्मनिगलं कृपे काकस्यैकं हितमिति हिनस्ति स्म नयनं विलीन स्वातन्त्र्यो वृषगिरिपतिस्त्वद्विह्यतिभिर्दिशत्येवं देवो जनितसुगतिं दण्डनगतिं निषादानां नेता कपिकुलपतिः कापि शबरी कुचेलः कुब्जासा व्रजयुवतयो माल्यकृदिते अमीषां निम्नत्वं वृषगिरिपतेरुन्नतिपमति प्रभूतैः स्तोत्रैभिः प्रसभमनुकम्पे समयसि त्वया दुष्टस्तुष्टिं भजति परमेष्टि निजपदे वहन्मूर्तिरष्टो विहरति मृडानि परिवूढः बिभर्ति स्वाराज्यं वृषशिखरि शृङ्गारिकरुणे शुनासीरो देवासुरसमरनासीर सुभुटः दये दुग्धो धन्वद्वैति युत सुधा सिन्धुनयत स्त्वदाश्लेषान् नित्यं जनितमृत सञ्जीवनदशाः स्वदन्ते दान्तेभ्यः श्रुतिवदन कर्पूरगुलिका विशृण्वन्तश्चित्तं वृषशिखरि विश्वम्भरगुणाः जगज्जन्मस्तेम प्रलय रचना केलिरसिको विमुक्त्येकद्वारं विघटितकवाटं प्रणयिनाम् इति त्वया यत्तं द्वितयमुपधीकृत्य करुणे विशुद्धानां वाचां वृषशिखरिनाथः स्तुतिपदं कलिक्षोभोन्मीलक्षिति कलुष कूलङ्कषजवैर्रणुच्छेदे रेतैरवट तटवैषम्यरहितैः प्रवाहैस्ते पद्मासहचर परिष्कारिणि कृपे विकल्पन्ते नल्पा वृषशिखरिणो निर्जरगुणाः किलं चेतो वृत्तेः किमिदमिति विस्मरे भुवनं कृपे सिंहक्ष्मा भृत्कृतमुखचमत्कारकरणं भरन्यासच्छन्न प्रबल वृजिन प्राभृतभृतां प्रतिप्रस्थानं ते श्रुतिनगर शृङ्गाट खजुषः त्रिविधचिदचित्सत्तास्तेम प्रवृत्तिनियामिका वृषगिरिविभोरिच्छा सात्वं पराहता कृपणभरभृत्किङ्कुर्वाण प्रभूतगुणान्तरा वहसि करुणे वैचच्छन्यं मदीक्षणसाहये वृषगिरिपतेर्हद्या विश्वावतारसहायिनी क्षपितन्निखिलावाद्या देवी क्षमा दिनेशेविता भुवनजननीं पुंसां भोगापवर्गविदायिनी वितमसि पदे व्यक्तिं नित्यां बिभर्षि दये स्वयमुदयिन सिद्धाद्या विस्कृताश्च शुभालया विविध विभवव्यूहा वासः परं च पदं विभोः वृषगिरिमुखेष्वेतेष्विच्छावधि प्रतिलब्धये दृढविनिहिता निःश्रेणिस्त्वं दये निजपर्वभिः हितमिति जगदृष्ट्या क्लुप्तैरक्लुप्तफलान्तरैर्रमति विहितैरन्यैर्धर्मायितैश्च यदृच्छया परिणत बहुच्छद्धा पद्मा सहाय दये स्वयं प्रदिशसि निजाभिप्रेतं न प्रशाम्य दपत्रपा अतिविधि शिविरैश्वर्यात् आत्मानुभूतिरसैर्जनान् आहृदय मिहोपचत्त
तैषान्मसङ्गदशार्तिनी तृषितजनतातीर्थस्नानक्रमक्ष पितैनसां वितरसि दये वीतातङ्का वृषाद्रि पतेः पदं वृषगिरिसुधासिन्धो जन्तुर्दये निहितस्त्वया भवभयपरितापच्चित्ते भजन्नगमर्शनं मुषितकलुषो मुक्तेरग्रे सुरैरभिर्पूर्यते स्वयमुपनस्तैस्वात्मानन्दप्रभृत्यनुबन्धिभिः अनितरजुषामन्तर्मूलेऽप्यपाय परिप्लवे कृतविदनगा विच्चैर्दशां कृपे यमवश्यतां प्रपदनफलप्रत्यादेशप्रसङ्गविवर्जितं प्रतिविधिमुपाधत्से सार्धं वृषाद्रिहितैषिणां क्षणाविलयिनां शास्त्रार्थनां फलाय निवेशिते पितृसुरगणे निर्वेशात्प्रगपि प्रलयं गते पितृगणे अधिगतवृषक्ष्मा बृह्णातां कालवशं वदां प्रतिभुवमिह व्याचक्यस्त्वां कृपे निरुपप्लवां त्वदुपसदनादद्यश्वो वा महाप्रलये विवाह वितरति निजं पदाम्बोजं वृषाचलशेखरः तदिह करुणे ततत्क्रीडा तरङ्गपरम्परा तरतमतया जुष्टा यास्ते दुरत्ययतां विदुः प्रणिहितधियां त्वत्सम्पृक्ते वृषाद्रिशिखामणौ प्रसृमरसुधाधाराकरा प्रसीदति भावना दृढमिति दये दत्ता स्वादं विमुक्तिवलाहकं निभृतगर्तो निध्यायन्ति स्थिराशय चातकाः कृपे विगतवेलया कृतसमग्रपोषैस्त्वया खलिज्वलनदुर्गते जगति कालमेघायितं वृषचितिधरादिषु स्थितिपदेषु सानुप्लवैर्वृषाद्रिपतिविग्रहैर्यपगता किलावग्रहैः प्रसूय विविधं जगत्तदभिवृद्धये त्वं दये समीक्षणविचिन्तन प्रभृतिभिः स्वयं तादृशैः विचित्रगुणचित्रितां विविधदोषवैदेशिकीं वृषाचलपतेस्तुनं विशसि मत्स्यकूर्मादिकां युगान्तसमयोचितं भजति योगनिद्रारसं वृषचितिभृदीश्वरे विहरणक्रमाञ्जाग्रति उदीर्णचतुरर्णवी कदनवेदिनीं मेदिनीं समृद्धतवती दये त्वदभिष्टया द्रष्टया सटापटलभीषणे सरबसाट्टहासोद्भटे स्फुरत्कृति परिस्फुटत् भुकुटिकेऽपि वक्त्रे कृते दये वृषगिरीशिर्तुर्धनुजडिं भत्तस्तना सरोजसदृशा दृशा समुदिता कृतिर्दृश्यसे प्रसक्तमधुना विधि प्रणिहितैः सपयोर्दकैः समस्तदुरितञ्चिता निगमगन्धिना त्वयं दये अशेषमविशेषताश्रिजगतञ्जनाद्रिशितुराचरमचीकरश्चरणपङ्कजेनाङ्कितं परश्वदतपोधन प्रतन सत्कृतपाकृत चितीश्वर पशुक्षरत् क्षत जङ्कुमस्थासकैः वृषाचलदयालुना ननु विहर्तुमालिप्यताः निधाय हृदये दये निहतरक्षितानां हितं कृपे कृतजगद्विते कृपणजन्तुचिन्तामणे रमा सहचरं चितौ रघुदुरीन यन्त्या त्वया व्यभज्यत सरित्पति सकृदवेक्षणात् तत्क्षणात् प्रकृष्टबहुपातकप्रशमहेतुना सेतुना कृपे पर्वतस्त्वया वृषगिरिशितुः क्रीडितं जगद्वितमशेषतस्तदिदिमत्तमथार्त्यते मदच्चलपरिच्युत प्रणतदुष्कृत प्रेक्षिते ते हतप्रबलदानवैर्हलधरस्य हैलाशतैः प्रभूतविबुधद्विषद्भरण खिन्न विश्वम्भरा वरापणयनच्छला त्वमवतार्य लक्ष्मीधरं निराकृतवती दये निगमसौधदीपश्रिया विपश्चिदविगीतया जगति गीतयान्दं तमः वृषाद्रिहयसादिनः पबलदोर्मरुत्प्रेङ्कित स्त्विषा स्फुटतटित
तैतद्गुणस्त्वदवसेकसंस्कारवान् करिष्यति दये कले प्रबलघर्मनिर्मूलनः पुनः कृतयुगाङ्करं भुवि कृपाणधराधरः विश्वोपकारमिति नाम सदा दुहाना मद्यापि देवे भवतीमवधीरयन्तं नाते निवेश वृषाद्रिपतौ दये त्वं पतेर्दये न्यस्तस्वरक्षणभरं त्वयि मां त्वयैव नैसर्गिकेन तरसा करुणेन युक्ता निम्नेतरेऽपि मयि ते विततिर्यदि स्यात् विस्मापयेदृशगिरीश्वरमप्यवार्या वेलातिलङ्घनदशेव महाम्बुराशेः विज्ञातशासनगतिर्विपरीतवृत्त्या वृत्रादिभिः परिचितां पदवीं भजामि एवं विधे वृषगिरीशदये मयि त्वां दीने विभो शमय दण्डधरत्वलीलां मा साहसोक्तिगणकुञ्चकवञ्चितान्यः पश्यत्सु तेषु विदधाम्यति साहसानि पद्मासहाय करुणेन रुणत्सि किं त्वं घोरं कुलिङ्गुशकुणेरिव चेष्टितं मे विक्षेपमर्हसि दये विपलायितेऽपि व्याजं विभाव्य वृषशैलपतेर्विहारं स्वाधीनसत्त्वसरणिस्त्वयमत्र जन्तौ द्राघीयसि दृढतरा गुणवागुरा त्वं सन्तन्यमानमपराधगणं विचिन्त्य त्रस्यामि हन्त भवती च विभावयामि अह्नाय मे वृषगिरीशदये जहीमा माशी विषग्रहणकेलि निभामवस्ताम् औत्सुक्यपूर्वमुपहूत्य महापराधान् मातः प्रसादयितुमिच्छति मे मनस्त्वाम् आलिह्यतान्निरवशेषमलब्धतृप्ति स्थाम्यस्म्यहो वृषगिरीशधृता दये त्वां जक्ष्णादृष्णा चलपति प्रतिदेपि न त्वां धर्मोपतप्त इव शीतलतामुदन्वान् सा मामरुन्तुदभरण्यसनानुवृत्ति स्वदीक्षणैः स्पृशदये तव केलिपद्मेः दृष्टेऽपि दुर्बलधियं दमनेऽपि दृप्तं श्रान्त्वापि धूलिरसिकं भजनेऽपि भीमं बद्ध्वा गृहान् वृषशैलपते दये मां त्वद्वारणं स्वयमनुग्रहशृङ्खलाभिः नाथ परं किमपि मे त्वयि नाथनीयं मातर्दये मयि कुरुष्व तथा प्रसादं बद्धाधरो वृषगिरिप्रणयीयतासौ मुक्तानुभूतिमिह दास्यति मे मुकुन्द निस्सीमवैभवजुषां मिषतां गुणानां स्तोतुर्दये वृषगिरीशगुणेश्वरीं त्वां तेरैव नूनमवशैरभिनन्दितं मे सत्यापितं तव बलादकुतो भयत्वम् अद्यापि तद्वशगिरीशदये भवत्या मारम्भमात्रमनिदं प्रथमस्तुतीनां सन्दर्शितस्त्वपरनिर्वहना सहेता मन्दस्य सा समिदं त्वयि वन्दिनो मे प्रायोदये त्वदनुभावमहाम्बुराशौ प्राचेतस प्रभृतयोऽपि वरं तटस्था तत्रावतीर्णमतलस्पृशमाप्लुतं मा पद्मापते प्रहसनोचितमाद्रियेताः वेदान्तदेशिकपते विनिवेश्य बालं देवो दयाशतकमेतदवादयन्मां वैहारिकेन विधिना समये गृहीतं विनयविशेषमेव वेङ्कटशैलनाथ अनवधिमधिकृत्य श्रीनिवासानुकम्पा मवितत विषयत्वाद्विश्रम वीडयन्ति विविधकुशलनीवि वेङ्कटेशप्रसूता स्तुतिर्यमनवद्या शोभते सत्त्वभाजां शतकमिदमुदारं सम्यगभ्यस्यमानान् वृषगिरिमधिरुह्य व्यक्तं मालोकयन्ति अनितशरणामादिराज्येऽभिषिञ्चे चिमितविमतपक्षा शार्गधन्वानुकम्पा विश्वानुग्रहमातरं व्यतिषजत्स्वर्गापवर्गां सुधा सद्रीचीमिति वेङ्कटेश्वर कविर्भक्त्या दयामस्तुत पद्मानामिह यद्विधेय भगवत्सङ्कल्पकल्पद्रुमात् वार्झञ्झामारुतदूतचूतनयत साम्पाति कोऽयं क्रमः कामं सन्तु मितः करम्बितगुणवद्यानि पद्यानि नः कस्यास्मिच्छतके सतम्बुकतके
दोषश्रुतिं क्षाम्यति निष्प्रत्यूहवृषाद्रि निर्जरजरत्कार चेले नोज्ज्वलत्वार् नोज्ज्वलन् दीनालम्बन दिव्यदम्पतिदया कल्लोल कोलाहलः इति कवितार्किकसिंहाय सर्वतन्त्र स्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु दयाशतकं सम्पूर्णं। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीरस्तु।